सर्वभूतानां तामियोपक्वये श्रियो रामचंद्र भगवान की जय स्वजात वेदो भग्ननिरुतिं मम पशोगश्चमख्यमावह जीवनं च दिशो दिशा साज्यन्त्रिवर्ति संयुक्तं वह्निना युजितं प्रियो गृहाण मङ्गलं दीपं त्रैलोक्यतिमिरापः भक्त्या दीपं प्रयच्छामि देवाय परमात्मने त्राहिमान्नरकाद्घोरात् दिव्यज्योतिर्नमोऽस्तु ते ॐ दाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो रामचन्द्र प्रचोदयात् रामपत्न्यै च विद्महे जनकपुत्र्यै च धीमहि तन्नः सीता प्रचोदयात् ॐ दीपाराधन मुहूर्त शुभ मुहूर्तो अस्तु प्रजा रामचंद्र भगवान की सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सभूमिं विश्वतो वृत्वा हत्यदिष्टद्दशाङ्गुलो पुरुषगेवेदकं सर्वं यद्भूतं यच्च भव्यम् उदामृतत्वशेषाणः यदन्नेनातिरोहति एतावानस्य महिमा अतोऽध्यायागुंश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वौदेत् पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि तस्मात् विराड जायत विराजो अधिपूरुषः सजातो अत्यरिच्यत पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यो ग्रीष्म इद्मः शरद्धविः सप्तास्यासन् परिदयः त्रिसप्तसमिधः कृताः देवा यद्यज्ञं तन्वानाः अबध्नन् पुरुषं पशो तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अगजन्त साध्यार्षयश्च ये तस्माद्यज्ञाः सर्वहुतः ऋतः सामानि जज्ञिरे छन्दागुंसयज्ञिरे तस्माद् यजस्तस्मादजायत तस्मादश्वा अजायन्त एकेशो भयाततः गावो हजज्ञिरे तस्माद्